श्रीमहालक्ष्मीस्तोत्रम्। ॐ श्रीरूपाय च विद्महे सुबुदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रृङ्बीजपूजिते देवी हरिवक्षिस्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्य सुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनुरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुबुदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रृङ्बीजपूजिते देवी हरिवक्षिस्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्य सुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनुरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुबुदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रृङ्बीजपूजिते देवी हरिवक्षिस्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्य सुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनुरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुबुदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रृङ्बीजपूजिते देवी हरिवक्षिस्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्य सुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनुरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुबुदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रृङ्बीजपूजिते देवी हरिवक्षिस्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे। भद्रे लक्ष्मी नमस्तुभ्यं मोक्षिलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्यसुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनुरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुबदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रृङ्बीज पूजिते देवी हरिवक्षि स्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्यसुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनुरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुबदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रृङ्बीज पूजिते देवी हरिवक्षि स्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्यसुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनुरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुबदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रृङ्बीज पूजिते देवी हरिवक्षि स्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्यसुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनुरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुबदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रृङ्बीज पूजिते देवी हरिवक्षि स्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्यसुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी। तनूरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुभदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीं बीजपूजिते देवी हरिवक्षि स्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्य सुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे। अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी। धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनूरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुभदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीं बीजपूजिते देवी हरिवक्षि स्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्य सुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे। अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी। धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनूरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। ॐ श्रीरूपाय च विद्महे सुभदाय च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। श्रीं बीजपूजिते देवी हरिवक्षि स्थलालये सर्वसौमङ्गलाधात्री महालक्ष्मी नमोऽस्तु ते। विद्यालक्ष्मी सुधासारे ज्ञानलक्ष्मी वसुप्रदे भद्रे लक्ष्मी नमस्तुभ्यं मोक्षलक्ष्मी प्रसीद मे। सर्वलक्षणलक्षण्ये सोममङ्गल्य सुविग्रहे स्वस्ति वाक् श्रीः सूची रूपे शान्तिरूपे सुखास्पदे। अष्टे ऐश्वर्यप्रदे लक्ष्मी अष्टलक्ष्मी सुपूजिते नित्ये ऐश्वर्यवरे लक्ष्मी नित्यानन्द स्वरूपिणी। धन धान्ये सुसन्तान धैर्य सौन्दर्य रूपिणी तनूरारोग्य सौभाग्ये सानन्द सिद्धिदायिनी। श्री महालक्ष्मी स्तोत्रम् सम्पूर्णम्।